गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलम्। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। हिभवक्त्राय च इन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय इष्टदायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रोक्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्रार्धविलसन्मस्तकाय च चरणावनतानर्धतारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे वन्द्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलम्।